श्रीमन्नारायणीयं एनभैदव दशकं युधिष्ठरुनि राजसूययागमु शिशुपालवध ततो मगधभूभृता चिरनिरोधसङ्क्लेशितं शताष्टकयुतायुतद्वितयमीशभूमिभृताम् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अयाचतसमागधक्षपणमेव किं भूयसा यिया सुरभिमागधं तदनुनारदोदीरितात् युधिष्ठिरमखोद्यमादुभयकार्यपर्याकुलः विरुद्धजयिनोद्वराद्भयसिद्धिरित्युद्धवे शशं सुशिनिजैः समं पुरमियेथ यौधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजो विजेत्य सहजैर्महीम् भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नहः भक्तदासायितं भवन्तमयिमागधे प्रहितवान् सभीमार्जुनं गिरिव्रजपुरं गतास्तधनुदेवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तम् आगधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्षसहजिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्यजरसुतं पवनजेन निष्पाटितं विमुच्यनृपतीन्मुदा समनुगृह्य भक्तिं पराम् दिदेशितगतस्पृहानपि च धर्मगुप्त्यै भुवः प्रचक् कृषियुधिष्ठिरे तदनुराजसूयाध्वरं प्रसन्नभृतकीभवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पते जादिकं। च कर्थकेमुकथ्यते नृपवरस्य भाग्योन्नतिः ततस्य वनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सपदि चेदिपो मुनिर्नृपेषु तिष्ठस्त्वो सभा जयति को जडः पशुपदुर्धुरूढं वटुम् इति त्वयि स दुर्वचो वितति मुद्वमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जाहृषे शिरो दनुजदारिणा स्वारिणा जनुसृतय लब्धया सततचिन्तया शुद्धधीः त्वया स परमेकतामधृतयोगिनां दुर्लभां ततस्सुमहिते त्वया क्रतुवरे निरूढे जनो ययो जयति धर्मजो जयति कृष्ण इत्यालपन् खलस्सतु सुयोधनो धुतमनः मयार्पितसभामुखे स्थलजलभ्रमादभ्रामीत् तदा हसितमूर्तितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामयात् युधिष्ठिरि राजसूययागमु अनु एपैदव दशकं समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द